नामस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशतीपाठं गत्वेन पाठे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेयवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजनीयान्मन्त्राणामिति कीलकं सोऽपि क्षेममाप्नोति सततं जाप्यतत्परः सिद्ध्यन्तो चाटनादेने वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यते न मन्त्रौ नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्गामिमाम्भरः कृत्वा